अकारान्तं पुल्लिंगम नाम देव। देवः देवौ देवः प्रथमा, देवं देवौ देवान् द्वितीया, देवेन देवाभ्यां देवैः तृतीया, देवाय देवाभ्यां देवेभ्यः चतुर्थी, देवात् देवाभ्यां देवेभ्यः पंचमी, देवस्य देवयोः देवानां षष्ठी, देवे देवयोः देवेषु सप्तमी। हे देव हे देवौ हे देवाः संबोधनम्। अकारान्तं नपुंसकलिंगम नाम वन। वनं वने वनानि प्रथमा, वनं वने वनानि द्वितीया, वनेन वनाभ्यां वनैः तृतीया, वनाय वनाभ्यां वनेभ्यः चतुर्थी, वनात् वनाभ्यां वनेभ्यः पंचमी, वनस्य वनयोः वनानां षष्ठी, वने वनयोः वनेषु सप्तमी। हे वन हे वने हे वनानि संबोधनम्। आकारान्तं स्त्रीलिंगम नाम माला। माला माले मालाः प्रथमा, माला माले मालाः द्वितीया, मालया मालाभ्यां मालाभिः तृतीया, मालायै मालाभ्यां मालाभ्यः चतुर्थी, मालायाः मालाभ्यां मालाभ्यः पंचमी, मालायाः मालयोः मालानां षष्ठी, मालायां मालयोः मालासु सप्तमी। हे माले हे मालाः संबोधनम्। इकारान्तं पुल्लिंगम नाम कवि। कविः कवी कवयः प्रथमा, कविं कवी कवीन् द्वितीया, कविना कविभ्यां कविभिः तृतीया, कवये कविभ्यां कविभ्यः चतुर्थी, कवेः कविभ्यां कविभ्यः पंचमी, कवेः कव्योः कवीनां षष्ठी, कवौ कव्योः कविषु सप्तमी। हे कवे हे कवी हे कवयः संबोधनम्। इकारान्तं स्त्रीलिंगम नाम मति। मतिः मती मतयः प्रथमा, मतिं मती मतिः द्वितीया, मत्या मतिभ्यां मतिभिः तृतीया, मतये मत्यै मतिभ्यां मतिभ्यः चतुर्थी, मतेः मत्याः मतिभ्यां मतिभ्यः पंचमी, मतेः मत्याः मत्योः मतीनां षष्ठी, मतौ मत्यां मत्योः मतिषु सप्तमी। हे मते हे मती हे मतयः संबोधनम्। इकारान्तं नपुंसकलिंगम नाम वारी। वारी वारिणी वारिणी प्रथमा, वारी वारिणी वारिणी द्वितीया, वारिणा वारिभ्यां वारिभिः तृतीया, वारिणे वारिभ्यां वारिभ्यः चतुर्थी, वारिणः वारिभ्यां वारिभ्यः पंचमी, वारिणः वारिणोः वारिणां षष्ठी, वारिणी वारिणोः वारिषु सप्तमी। हे वारे हे वारी हे वारिणी हे वारिणी संबोधनम्। दीर्घ इकारान्तं स्त्रीलिंगम नाम नदी। नदी नद्यो नद्यः प्रथमा,
नदीं नद्यौ नदीः द्वितीया नद्या नदीभ्यां नदीभिः तृतीया नद्यै नदीभ्यां नदीभ्यः चतुर्थी नद्यः नदीभ्यां नदीभ्यः पंचमी नद्यः नद्योः नदीनां षष्ठी नद्यां नद्योः नदीषु सप्तमी हे नदी हे नद्यौ हे नद्यः संबोधनम् उकारांत नामानि उकारांतं पुल्लिंगम नाम भानु भानुः भानु भानवः प्रथमा भानुं भानु भानून् द्वितीया भानुना भानुभ्यां भानुभिः तृतीया भानवे भानुभ्यां भानुभ्यः चतुर्थी भानोः भानुभ्यां भानुभ्यः पंचमी भानोः भान्वोः भानूनां षष्ठी भानौ भान्वोः भानुषु सप्तमी हे भानो हे भानु हे भानवः संबोधनम् उकारांतं स्त्रीलिंगम नाम धेनु धेनुः धेनु धेनवः प्रथमा धेनुं धेनु धेनुः द्वितीया धेन्वा धेनुभ्यां धेनुभिः तृतीया धेनवे धेन्वै धेनुभ्यां धेनुभ्यः चतुर्थी धेनोः धेन्वाः धेनुभ्यां धेनुभ्यः पंचमी धेनोः धेन्वाः धेन्वोः धेनूनां षष्ठी धेनौ धेन्वां धेनोः धेनुषु सप्तमी हे धेनो हे धेनु हे धेनवः संबोधनम् उकारांतं नपुंसकलिंगम नाम मधु मधु मधुनी मधुनी प्रथमा मधु मधुनी मधुनी द्वितीया मधुना मधुभ्यां मधुभिः तृतीया मधुने मधुभ्यां मधुभ्यः चतुर्थी मधुनः मधुभ्यां मधुभ्यः पंचमी मधुनः मधुनोः मधूनां षष्ठी मधुनी मधुनोः मधुषु सप्तमी हे मधो हे मधु हे मधुनी हे मधुनी संबोधनम् ऋकारांत नामानि ऋकारांतं पुल्लिंगम नाम पितृ पिता पितरौ पितरः प्रथमा पितरं पितरौ पितॄन् द्वितीया पित्रा पितृभ्यां पितृभिः तृतीया पित्रे पितृभ्यां पितृभ्यः चतुर्थी पितुः पितृभ्यां पितृभ्यः पंचमी पितुः पित्रोः पितॄणां षष्ठी पितरी पित्रोः पितृषु सप्तमी हे पितर हे पितः हे पितरौ हे पितरः संबोधनम् ऋकारांतं स्त्रीलिंगम नाम मातृ माता मातरौ मातरः प्रथमा मातरं मातरौ मातृः द्वितीया मात्रा मातृभ्यां मातृभिः तृतीया मात्रे मातृभ्यां मातृभ्यः चतुर्थी मातुः मातृभ्यां मातृभ्यः पंचमी मातुः मात्रोः मातॄणां षष्ठी मातरी मात्रोः मातृषु सप्तमी हे मातर हे मातः हे मातरौ हे मातरः संबोधनम् व्यंजनांत नामानि तकारांतं पुल्लिंगम नाम मरुत् मरुत् मरुतौ मरुतः प्रथमा मरुतं मरुतौ मरुतः द्वितीया मरुता मरुद्भ्यां मरुद्भिः तृतीया मरुते मरुद्भ्यां मरुद्भ्यः चतुर्थी मरुतः मरुद्भ्यां मरुद्भ्यः पंचमी मरुतः मरुतोः मरुतां षष्ठी मरुति मरुतोः मरुत्सु सप्तमी हे मरुत् हे मरुद्
हे मरुतौ हे मरुतः संबोधनम। तकारांतम स्त्रीलिंगम नाम सरित सरित सरितौ सरितः प्रथमा सरितं सरितौ सरितः द्वितीया सरिता सरिद्भ्यां सरिद्भिः तृतीया सरिते सरिद्भ्यां सरिद्भ्यः चतुर्थी सरितः सरिद्भ्यां सरिद्भ्यः पंचमी सरितः सरितोः सरितां षष्ठी सरिति सरितोः सरित्सु सप्तमी हे सरित हे सरिद हे सरितौ हे सरितः संबोधनम। तकारांतम नपुंसकलिंगम नाम जगत जगत जगति जगन्ति प्रथमा जगत जगति जगन्ति द्वितीया जगता जगद्भ्यां जगद्भिः तृतीया जगते जगद्भ्यां जगद्भ्यः चतुर्थी जगतः जगद्भ्यां जगद्भ्यः पंचमी जगतः जगतोः जगतां षष्ठी जगति जगतोः जगत्सु सप्तमी हे जगत हे जगति हे जगन्ति संबोधनम। सकारांतम पुल्लिंगम नाम चंद्रमस चंद्रमः चंद्रमसौ चंद्रमसः प्रथमा चंद्रमसं चंद्रमसौ चंद्रमसः द्वितीया चंद्रमसा चंद्रमोभ्यां चंद्रमोभिः तृतीया चंद्रमसे चंद्रमोभ्यां चंद्रमोभ्यः चतुर्थी चंद्रमसः चंद्रमोभ्यां चंद्रमोभ्यः पंचमी चंद्रमसः चंद्रमसोः चंद्रमसां षष्ठी चंद्रमसी चंद्रमसोः चंद्रमसु चंद्रमसु सप्तमी हे चंद्रमः हे चंद्रमसौ हे चंद्रमसः संबोधनम। सकारांतम स्त्रीलिंगम नाम अप्सरस अप्सराः अप्सरसौ अप्सरसः प्रथमा अप्सरसं अप्सरसौ अप्सरसः द्वितीया अप्सरसा अप्सरोभ्याम् अप्सरोभिः तृतीया अप्सरसे अप्सरोभ्याम् अप्सरोभ्यः चतुर्थी अप्सरसः अप्सरोभ्याम् अप्सरोभ्यः पंचमी अप्सरसः अप्सरसोः अप्सरसां षष्ठी अप्सरसि अप्सरसोः अप्सरस्सु सप्तमी हे अप्सरः हे अप्सरसौ हे अप्सरसः संबोधनम। सकारांतम नपुंसकलिंगम नाम पयस पयः पयसि पयांसि प्रथमा पयः पयसि पयांसि द्वितीया पयसा पयोभ्यां पयोभिः तृतीया पयसे पयोभ्यां पयोभ्यः चतुर्थी पयसः पयोभ्यां पयोभ्यः पंचमी पयसः पयसोः पयसां षष्ठी पयसि पयसोः पयस्सु पयस्सु सप्तमी हे पयः हे पयसि हे पयांसि संबोधनम। वत् प्रत्ययान्तम विशेषणम पुल्लिंगम भगवत भगवान भगवन्तौ भगवन्तः प्रथमा भगवन्तं भगवन्तौ भगवतः द्वितीया भगवता भगवद्भ्यां भगवद्भिः तृतीया भगवते भगवद्भ्यां भगवद्भ्यः चतुर्थी भगवतः भगवद्भ्यां भगवद्भ्यः पंचमी भगवतः भगवतोः भगवतां षष्ठी भगवती भगवतोः भगवत्सु सप्तमी हे भगवन् हे भगवन्तौ हे भगवन्तः संबोधनम। मत् प्रत्ययान्तं विशेषणं पुल्लिंगम श्रीमत् श्रीमान् श्रीमन्तौ श्रीमन्तः प्रथमा श्रीमन्तं श्रीमन्तौ श्रीमन्तः श्रीमतः द्वितीया श्रीमता श्रीमद्भ्यां श्रीमद्भिः तृतीया श्रीमते श्रीमद्भ्यां श्रीमद्भ्यः चतुर्थी श्रीमतः श्रीमद्भ्यां श्रीमद्भ्यः पंचमी श्रीमतः श्रीमतोः श्रीमतां षष्ठी श्रीमती श्रीमतोः श्रीमत्सु सप्तमी हे श्रीमन् हे श्रीमन्तौ हे श्रीमन्तः संबोधनम। इन्नन्तं विशेषणं पुल्लिंगम शशिन् शशि शशिनौ शशिनः प्रथमा
शशिनं शशिनौ शशिनः द्वितीया शशिना शशिभ्यां शशिभिः तृतीया शशिने शशिभ्यां शशिभ्यः चतुर्थी शशिनः शशिभ्यां शशिभ्यः पंचमी शशिनः शशिनोः शशिनां षष्ठी शशिनी शशिनोः शशिषु सप्तमी हे शशिन हे शशिनौ हे शशिनः संबोधनम् इन्नन्तं विशेषणं नपुंसकलिंगम भाविन भावी भाविनी भाविनी प्रथमा भावी भाविनी भाविनी द्वितीया भाविना भाविभ्यां भाविभिः तृतीया भाविने भाविभ्यां भाविभ्यः चतुर्थी भाविनः भाविभ्यां भाविभ्यः पंचमी भाविनः भाविनोः भाविनां षष्ठी भाविनी भाविनोः भाविषु सप्तमी हे भाविन हे भाविनी हे भाविनी संबोधनम् अन्नन्तं पुल्लिंगम नाम आत्मन आत्मा आत्मानौ आत्मानः प्रथमा आत्मानं आत्मानौ आत्मानः द्वितीया आत्मनः द्वितीया आत्मना आत्मभ्याम आत्मभिः तृतीया आत्मने आत्मभ्याम आत्मभ्यः चतुर्थी आत्मनः आत्मभ्याम आत्मभ्यः पंचमी आत्मनः आत्मनोः आत्मनां षष्ठी आत्मनि आत्मनोः आत्मसु सप्तमी हे आत्मन हे आत्मानौ हे आत्मानः संबोधनम् अन्नन्तं पुल्लिंगम नाम राजन राजा राजानौ राजानः प्रथमा राजानं राजानौ राज्ञः द्वितीया राज्ञा राजभ्यां राजभिः तृतीया राज्ञे राजभ्यां राजभ्यः चतुर्थी राज्ञः राजभ्यां राजभ्यः पंचमी राज्ञः राज्ञोः राज्ञां षष्ठी राज्ञी राजनी राज्ञोः राजसु सप्तमी हे राजन हे राजानौ हे राजानः संबोधनम् अन्नन्तं नपुंसकलिंगम नाम जन्मन जन्म जन्मनि जन्मानि प्रथमा जन्म जन्मनि जन्मानि द्वितीया जन्मना जन्मभ्यां जन्मभिः तृतीया जन्मने जन्मभ्यां जन्मभ्यः चतुर्थी जन्मनः जन्मभ्यां जन्मभ्यः पंचमी जन्मनः जन्मनोः जन्मनां षष्ठी जन्मनि जन्मनोः जन्मसु सप्तमी हे जन्मनि हे जन्मानि संबोधनम् अन्नन्तं नपुंसकलिंगम नाम नामन नाम नामनि नाम्नि नामानि प्रथमा नाम नामनि नाम्नि नामानि द्वितीया नाम्ना नामभ्यां नामभिः तृतीया नाम्ने नामभ्यां नामभ्यः चतुर्थी नाम्नः नामभ्यां नामभ्यः पंचमी नाम्नः नाम्नोः नाम्नां षष्ठी नाम्नि नामनि नाम्नोः नामसु सप्तमी हे नामन हे नाम हे नाम्नि हे नाम्नि हे नामानि संबोधनम् चकारान्तं स्त्रीलिंगम नाम वाच वाक् वाग् वाचौ वाचः प्रथमा वाचं वाचौ वाचः द्वितीया वाचा वाग्भ्यां वाग्भिः तृतीया वाचे वाग्भ्यां वाग्भ्यः चतुर्थी वाचः वाग्भ्यां वाग्भ्यः पंचमी वाचः वाचोः वाचां षष्ठी वाची वाचोः वाक्षु सप्तमी हे वाक् हे वाग् हे वाचौ हे वाचः संबोधनम् षकारान्तं स्त्रीलिंगम नाम दिश दिक् दिग् दिशौ दिशः प्रथमा दिशं दिशौ दिशः द्वितीया दिशा दिग्भ्यां दिग्भिः तृतीया दिशे दिग्भ्यां दिग्भ्यः चतुर्थी दिशः दिग्भ्यां दिग्भ्यः पंचमी दिशः दिग्भ्यां दिग्भ्यः पंचमी दिशः दिशोः दिशां षष्ठी दिशि दिशोः दिक्षु सप्तमी हे दिक् हे दिग् हे दिशौ
हे दिशः संबोधनम. जकारांतम पुल्लिंगम नाम वणिज. वणिक वणिग वणिजौ वणिजः प्रथमा. वणिजं वणिजौ वणिजः द्वितीया. वणिजा वणिग्भ्यां वणिग्भिः तृतीया. वणिजे वणिग्भ्यां वणिग्भ्यः चतुर्थी. वणिजः वणिग्भ्यां वणिग्भ्यः पंचमी. वणिजः वणिजोः वणिजां षष्ठी. वणिजी वणिजोः वणिक्षु सप्तमी. हे वणिक हे वणिग हे वणिजौ हे वणिजः संबोधनम. जकारांतम स्त्रीलिंगम नाम स्रज. स्रक स्रग स्रजौ स्रजः प्रथमा. स्रजं स्रजौ स्रजः द्वितीया. स्रजा स्रग्भ्यां स्रग्भिः तृतीया. स्रजे स्रग्भ्यां स्रग्भ्यः चतुर्थी. स्रजः स्रग्भ्यां स्रग्भ्यः पंचमी. स्रजः स्रजोः स्रजां षष्ठी. स्रजी स्रजोः स्रक्षु सप्तमी. हे स्रक हे स्रग हे स्रजौ हे स्रजः संबोधनम. हे सर्व तक्ते पुन्हा पुन्हा ऐका आणि पाठांतर करा.